तत्पुरुष समासस्य पुनः द्वौ भेदौ कर्मधारयः एवं द्विगुः एतेषु चतुर्विधेषु समासेषु यः समासः न अंतर्भवति सः समासः केवल समासः इति वा उच्यते सुप्सुपा समासः इति वा उच्यते। एतेषां विषयेपि अध्ययनं सम्पन्नं। नाम एतेषां विषये नाम केवल समासः केन सूत्रेण भवति तस्य उदाहरणानि कीदृशी भवन्ति इति अस्माभिः दृष्टम्। इदानीम् अव्ययीभाव समासः अस्माभिः अधीयमानः अस्ति। अव्ययीभाव समासः यः वर्तते अयं पूर्वपदार्थ प्रधानः भवति। प्रायः प्रायः इति पदम् अवश्यं प्रयोक्तव्यम्। तर्हि प्रायः अव्ययीभाव समासः पूर्वपदार्थ प्रधानः भवति। तर्हि इदानीम् अव्ययीभाव समास विधायकं प्रधानं सूत्रं यद्वर्तते तत्सूत्रम् अस्माभिः पठितम्। किं तत्सूत्रम् इति चेत् अव्ययं विभक्ति समीप समृद्धि इत्यादि सूत्रम्। तस्य सूत्रस्य सर्वाणि उदाहरणानि पठितानि एवं तत्र ये विशिष्टाः अंशाः आगताः विचारणीयाः तेपि अधीताः। यथा यथा अस्माभिः पठितं किम् अत्र सादृश्यार्थे पूर्वमेव समासः कृतः पुनः समासः किमर्थं क्रियते इति चेत् एतद्विषयेपि अस्माभिः पठितमस्ति। अनन्तरम् इदानीं कानिचित् इतोपि सूत्राणि सन्ति यैः सूत्रैः अव्ययीभावसमासः विधीयते। तत्र नियमसूत्रम् इदानीम् उच्यते। नियमसूत्रं वर्तते किञ्चित्। किं तद् नियमसूत्रम् इति चेत् सूत्रं वर्तते यथा सादृश्ये इति सूत्रम्। यथा असादृश्ये इति पदविभागः द्विपदात्मकं सूत्रं वर्तते। यथा असादृश्ये इति सूत्रं वर्तते द्विपदात्मकं सूत्रं नियमसूत्रम् इदं। सूत्राणि षड्विधानि भवन्ति इत्युक्तं खलु। संज्ञासूत्रं, परिभाषासूत्रं, विधिसूत्रं, नियमसूत्रम्, अतिदेशसूत्रम्, अधिकारसूत्रम्। तर्हि तेषु षड्विधेषु सूत्रेषु इदं सूत्रं नियमसूत्रं भवति। नियमः, रूल्। कः नियमः क्रियते अनेन सूत्रेण पश्यन्तु। भवतां सकाशे मूलग्रन्थः अस्ति खलु। अस्माभिः प्रथमपाठे भवतां कृते लिंक प्रेषितः। तत्र सिद्धान्तकौमुद्याः मूलग्रन्थः अस्ति भवतां सर्वेषां सकाशे। समूहे एव तद् लिंक प्रेषितम् अस्माभिः। तत्र पश्यन्तु इदानीं समास प्रकरणे अव्ययीभाव समासे यथा असादृश्ये इति सूत्रं पश्यन्तु। असादृश्ये एव यथा शब्दः समस्यते तेन इह न। इदानीं नियमसूत्रम् इत्युक्तं खलु। इदं नियमसूत्रं वर्तते। किं सूत्रं? यथा सादृश्ये। यथा सादृश्ये इति छेदः नास्ति सूत्रस्य। छेदः नाम पदविच्छेदः। यथा असादृश्ये इति वर्तते छेदः, विभागः। विभागः कथं वर्तते अस्य सूत्रस्य? यथा सादृश्ये इति न, यथा असादृश्ये। सदृशः, सदृशः नाम सेम। सदृशस्य भावः सादृश्यम्।
न सादृश्यम असादृश्यम। पश्यन्तु, अनेन सूत्रेण नियमः क्रियते इत्युक्तं खलु। नियमः इत्यस्य कोऽर्थः? नियमः यदा भवति तदानीम् एवकारः भवति तत्र। एवा, ओन्ली। नियमः यदा भवति तदानीं तत्र किं भवति? एवकारः भवति, ओन्ली। ओन्ली इति उक्तं चेत् सः नियमः भवति खलु। अतः सूत्रार्थः एवं क्रियते। पश्यन्तु अस्य सूत्रस्य एतेषां सूत्राणां प्रक्रियादिकम् अहं प्रेषयिष्यामि। इदानीं भवन्तः मूलग्रन्थं पश्यन्तु। मूलग्रन्थः अस्माभिः यः प्रेषितः भवतां कृते लिङ्क् सिद्धान्तकौमुद्याः, तत्र समासप्रकरणे यथा सादृश्ये इति सूत्रम् उद्घाटयन्तु भवतु। असादृश्ये एव यथा शब्दः समस्यते, अयमेव सूत्रार्थः। दिस इज द मीनिंग ऑफ दिस फार्मूला। कहा? असादृश्ये एव। in the meaning of insimilarity only. सिमिलैरिटी नाम सादृश्यम। सादृश्य भिन्ने अर्थे एव यथा शब्दः समस्यते। पश्यन्तु, यथा इति शब्दः अस्ति खलु, तस्य शब्दस्य बहवः अर्थाः सन्ति। यथा इति शब्दस्य बहवः अर्थाः सन्ति। तेषु अर्थेषु सादृश्यम इत्यपि कश्चित् अर्थः। सादृश्यम नाम सिमिलैरिटी। पश्यन्तु, तर्हि सिमिलैरिटी इत्यस्मिन् अर्थे यः शब्दः अस्ति तस्मिन् अर्थे तु समासः न भवति इत्यर्थः। अवगतम्? सूत्रार्थः एवं वर्तते। असादृश्ये एव यथा शब्दः समस्यते तेन इह न। यथा हरिस्तथा हरः। पश्यन्तु, यथा हरिः तथा हरः। हरः इत्युक्ते शिवः, हरिः इत्युक्ते विष्णुः। तर्हि यथा हरिस्तथा हरः इति यद् वाक्यं वर्तते, अस्मिन् वाक्ये यथा इति शब्दः सिमिलैरिटी इत्यस्मिन् अर्थे वर्तते। तर्हि इदानीम् अत्र अव्ययीभाव समासः न भविष्यति। सादृश्यार्थे समासः कृतः खलु। अस्माभिः पूर्वपाठे पठितं सूत्रं किं वर्तते? अव्ययं विभक्ति समीप समृद्धि वृद्ध्यर्थाभावात्यया संप्रति शब्द प्रादुर्भाव पश्चात् यथानुपूर्व्य यौगपद्य सादृश्य संपत्ति साकल्यान्त वचनेषु। सादृश्य किमुदाहरणं मुक्तम् अस्य? सदृशः सख्या। सदृशः सख्या ससखी। पश्यन्तु, तर्हि सादृश्यार्थे अस्माभिः सः इति अव्ययं स्वीकृतं, न तु यथा इति। पश्यन्तु, भवतां मनसि अयं प्रश्नः स्यात्। भवतां मनसि अयं प्रश्नः स्यात्, अव्ययं विभक्ति इत्यादि सूत्रेण सादृश्यार्थे यः अव्ययीभाव समासः कृतः, सः समासः यथा इति अव्ययेन सह कुतो न भवति? यथा इति अव्ययं समर्थेन सुबन्तेन सह कस्मात् कारणात् न समस्यते इति भवतां मनसि प्रश्नः स्यात्। किमर्थम् इति चेत् यथा इति अव्ययं वर्तते। यथा इति किं वर्तते? अव्ययं वर्तते। सादृश्यार्थे अपि अस्ति सः। पश्यन्तु, यथा इति शब्दः अव्ययं वर्तते। यथा इति शब्दस्य बहवः अर्थाः सन्ति। तेषु अर्थेषु
सादृश्यम् इत्यपि एकः अर्थः वर्तते। तर्हि अव्ययं विभक्ति इत्यादि सूत्रेण सादृश्यार्थे समासः कृतः खलु। सादृश्यार्थे समासः कृतश्चेत् यथा हरिः तथा हरः इत्यत्र यथा इति शब्दः हरिः इति शब्देन सह कुतो न समस्यते। किं भोः आक्षेपम् अवगच्छन्ति वा? आर यू अंडरस्टैंडिंग द ऑब्जेक्शन? आक्षेपम् अवगच्छन्ति वा भवन्तः? महोदय पुनरेकवारं वदतु। हाँ, आक्षेपः अयमस्ति, अव्ययं विभक्ति इत्यादि सूत्रम् अस्ति खलु। तस्मिन् सूत्रे यथार्थे विद्यमानम् अव्ययं समर्थेन सुबन्तेन सह समस्यते इति उक्तं वा न वा? तस्य उदाहरणं किम्? सदृशः सख्या, ससखी। ससखी। ससखी इत्यत्र यथा शब्दः किमर्थं नास्ति? यथा इति शब्दः अपि अव्ययम् अस्ति खलु। और ससखी इत्यत्र यथा इति अर्थः अपेक्षितः अस्माकं, सादृश्यम् इत्यर्थः अपेक्षितः अस्माकं। तर्हि यथा इति शब्दः सादृश्यार्थे वर्तते, अव्ययम् अपि अस्ति। तस्य समासः सखी इत्यनेन सह किमर्थं न भवति? अवगतम्? इदानीम् इतोपि भवतां सम्यक् बोधः भवेत् प्रकारान्तरेण वदामि। नाम महोदय अत्र यथा सखी इति कोऽपि समासः किमर्थं न भवति इति वा? यथा सादृश्ये इति सूत्रम् अस्ति खलु, तेन कारणेन न भवति। अस्तु, इदानीम् अन्यत् एकम् उदाहरणं वदामि, पश्यन्तु। यथाशक्ति, यथाशक्ति इत्यत्र यथा शब्दः अस्ति, तस्य समासः किमर्थं जातः? शक्तिमनतिक्रम्य। तर्हि तत्र यथा इति शब्दः सादृश्यार्थे नास्ति, अतः समासः जातः यथा शब्देन। अवगतम्? ससखी इत्यत्र सख्या सदृशः ससखी, तत्र सादृश्यार्थे विद्यमानः यथा इति शब्दः किमर्थं न स्वीकृतः इति चेत् इदं सूत्रं यथा सादृश्ये इति नियमसूत्रमेव कारणम्। यथा सादृश्ये इति सूत्रं किं कथयति? यथा सादृश्ये इति सूत्रं किं कथयति? The word yatha is compounded only when it does not convey similarity. किं भोः अवगच्छन्ति? The word yatha is compounded only when it does not convey similarity. यथाशक्ति इत्यत्र यथा शब्दः सादृश्य रूपम् अर्थं न बोधयति, अतः तत्र निषेधः नास्ति समासस्य यथा शब्देन सह। किन्तु ससखी इत्यत्र यथा शब्दः यदि प्रयुज्यते, यदि इफ, तर्हि सादृश्यार्थे भविष्यति सः। सादृश्यार्थे तु यथा शब्दः न समस्यते, सादृश्य भिन्ने अर्थे एव समस्यते। अवगतम्? महोदय एकः प्रश्नः अस्ति। तत्र सूत्रे यत् सादृश्यम् इति अस्ति, अव्ययं विभक्ति, तस्य कृते एव एतादृशी चर्चा भवति खलु। सूत्रे यथा इति शब्दम् अस्ति, तत्तु भिन्नम् अस्ति खलु। न, अनेन सूत्रेण अर्थनिर्धारणं कृत्वा नियमः क्रियते। यथा शब्दविषये अस्माभिः निर्धारणं न क्रियते। यथा शब्दः यदि सादृश्यार्थे अस्ति तर्हि तदानीं तु समासः न भविष्यति। नाम नियमः कः अस्ति सूत्रस्य इति चेत् सादृश्य भिन्ने अर्थे एव यथा शब्दः समस्यते। अवगतम्? भवता उक्तं खलु यथा इति सूत्रे शब्दः अस्ति, तस्य चत्वारः अर्थाः सन्ति, तत्र अपि सादृश्यम् एकम् अर्थम् अस्ति खलु। सादृश्यम् इति अर्थः अस्ति खलु। तस्य उदाहरणं किम्? तस्य उदाहरणं सासखी। न, सासखी इति सादृश्यस्य उदाहरणं। ससखी न,
हाँ, हरेः हाँ। सादृश्यम्, हरेः सादृश्यम्। इदानीं तत्रापि यथा शब्दः नास्ति, पश्यन्तु। ओ ओ अवगतम्? अव्ययं तत्र समस्तपदे यथा इति भोः, भागः यथा इति अव्ययम् वर्तते। हा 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 तर्हि यथा इति शब्दस्य सुबन्तेन सह समासः भवेत् खलु। यथा शब्दः सादृश्यार्थे अस्ति, तर्हि कुतो न भवति इति भवतां प्रश्नः भवेत् इदानीम्। आम्, तस्य समाधानम् इदमेव सूत्रम्। अस्तु, धन्यवादः। नाम सादृश्य भिन्ने अर्थे एव यथा शब्दः समस्यते। अतः हरेः सादृश्यं सहरि, सदृशः सख्या सखी इत्यादिषु उदाहरणेषु यथा शब्दः न स्वीकृतः। किमर्थम् इति चेत् तत्र यथा शब्दः सादृश्यार्थे स्यात्। सादृश्यार्थे तु समासः निषिद्धः अस्ति यथा शब्दस्य। अवगतं सर्वैः? भोः, अवगतं वा? आमां जी, आमां। महान् प्रमोदः। पुस्तकम् उद्घाटितं वा न वा भवद्भिः? टेक्स्ट बुक पुरतः अस्ति चेत् इतोपि स्पष्टं भवति सम्यक्। अतः मया उक्तम्। अथापि भवतु भवतु। अथापि अहं पठाम्येव अत्र मूलग्रन्थे यद् वर्तते टेक्स्ट बुक अहं पठामि, चिन्ता नास्ति। किन्तु भवतां पुरतः पुस्तकं भवति चेत् इतोपि शीघ्रं भवन्तः ज्ञास्यन्ति, तदेव अस्ति। इतरथा अहं व्याख्यां तु करिष्याम्येव अत्र। भवतु। तर्हि एतावता अयमर्थः। तर्हि एतावता इदानीं पुनः सूत्रार्थं पठामि, ध्यानेन श्रूयतां। भवद्भिः यद्यद् अवगतं तस्य पुनरालोचनं भवति। यथा सादृश्ये, यथा राजा इत्यत्रापि न भवति समासः। कोऽपि पृच्छति महाशयः, यथा राजा इत्यत्रापि न भवति। यथा राजा तथा प्रजा, यथा राजा तथा प्रजा। अत्रापि यथा शब्दः सादृश्यार्थे अस्ति। समासः भवेत् खलु, अव्ययीभाव समासः सादृश्यार्थे। सूत्रम् अस्ति अव्ययं विभक्ति समीप समृद्धि इति। यथा शब्दस्य चत्वारः अर्थाः: योग्यता, वीप्सा, पदार्थानतिवृत्तिः, सादृश्यम्। तर्हि सादृश्यार्थे भवेत् खलु समासः इति चेत् न भवति। नियमः कृतः। यथा सादृश्ये इति नियमसूत्रम्, अनेन सूत्रेण नियमः कृतः। कः नियमः कृतः? असादृश्ये एव यथा शब्दः समस्यते। The word yatha is compounded only when it does not convey similarity. अवगतम्? किन्तु यथा राजा तथा प्रजा इत्यत्र यथा शब्दः सिमिलैरिटी इत्यस्मिन् अर्थे अस्ति। अतः न भविष्यति तत्र समासः। सादृश्यार्थे समासः भविष्यति, किन्तु यथा शब्देन सह न भविष्यति। यथा सादृश्य तत् सूत्रमेव तत्र सम्यक्तया अस्ति खलु जी। तत्र यथा असादृश्ये तत्रैव अत्र उत्तरमपि अस्ति खलु। असादृश्ये, असादृश्ये, असादृश्ये तत्रैव अस्ति, उत्तरम् अस्ति एव, स्पष्टं वर्तते सूत्रम्। भवतु, अग्रे गच्छामः वा? आं जी, गच्छेम। यथा सादृश्ये असादृश्ये एव यथा शब्दः समस्यते, तेन इहना यथा हरिस्तथा हरः। हरेरुपमानत्वं यथा शब्दो द्योतयति। हरेरुपमानत्वं यथा शब्दो द्योतयति। यथा हरिस्तथा हरः इत्यस्य कोऽर्थः? यथा हरिस्तथा हरः इत्यस्य अर्थः वर्तते एज इज हरि सो इज हरा। एज इज हरि सो इज हरा। यथा हरिः तथा हरः। तर्हि अत्र न भविष्यति समासः। The term यथा conveys resemblance with Hari. पश्यन्तु,
यथा शब्दः हरेः उपमानत्वं द्योतयति। पश्यन्तु अस्याः पंक्तेः कः अर्थः? इयं या पंक्तिः वर्तते, हरेरुपमानत्वं यथा शब्दो द्योतयति। The term यथा conveys resemblance with Hari. मया पूर्वस्मिन् पाठे उक्तं खलु, उपमानम् उपमेयं सादृश्य धर्मः उपमावाचकः शब्दः इति। तर्हि अत्र यथा इति शब्दः हरेः उपमानत्वं द्योतयति। चंद्र इव मुखं, पश्यन्तु उदाहरणं वदामि। चंद्र इव मुखं, चंद्रः उपमानं, मुखम् उपमेयं। तद्वदेव यथा हरिस्तथा हरः, हरिः उपमानं, हरः उपमेयः। अवगतम्? येन सह तुलना क्रियते तद् उपमानम्, यस्य तुलना क्रियते तद् उपमेयम्। तर्हि यथा इति शब्दः कस्य कृते प्रयुक्तः अत्र? उपमावाचकः। यथा शब्दः कस्य कृते प्रयुक्तः? उपमानवाचकः। यथा शब्दः हरस्य कृते न प्रयुक्तः, हरेः कृते प्रयुक्तः। यथा शब्दः हरेः कृते प्रयुक्तः, न तु हरस्य कृते। अतः हरिः उपमानं, हरः उपमेयः। इदानीम् अहं विपरीतं वाक्यं वदामि, शृण्वन्तु। उल्टा विपरीतं वाक्यं वदामि। यथा हरः तथा हरिः। इदानीम् उपमानः कः, उपमेयः कः? हरः उपमानः। समीचीनं। तर्हि भवद्भिः अवगतं खलु? तर्हि यथा इति शब्दस्य प्रयोगः येन सह क्रियते सः उपमानं भवति। तर्हि यथा इति शब्दस्य प्रयोगः हरिः इत्यनेन सह कृतः। तर्हि हरिः उपमानम् अस्ति इति केन ज्ञायते? यथा इति शब्देन ज्ञायते। हरिः उपमानं वर्तते इत्यस्य ज्ञानं कदा भवति अस्माकं? यदा हरिः इति शब्देन सह यथा इति शब्दः प्रयुज्यते। तर्हि अत्र हरिः उपमानः वर्तते इत्यस्य द्योतनं, द्योतनं नाम सूचनं, बोधनं यथा शब्देन ज्ञायते। तदेव उक्तं वर्तते, हरेः उपमानत्वं यथा शब्दो द्योतयति। तेन, तेन इत्युक्ते दस् अथवा हेन्स्, सादृश्य इति वा यथार्थ इति वा प्राप्तं निषिध्यते। दिस इज द कंक्लूजन। अस्य सूत्रस्य सारांशः अयमेव वर्तते। कः सारांशः वर्तते अस्य सूत्रस्य? यथा शब्दस्य चत्वारः अर्थाः उक्ताः खलु। योग्यता, वीप्सा, पदार्थानतिवृत्तिः, सादृश्यम्। तस्मिन् अर्थे यः समासः प्राप्तः यथा शब्देन, अथवा सादृश्यार्थे यः समासः प्राप्तः, सदृशः, सख्या, ससखी, तत्र उभयत्रापि समासः न भवति, यथा शब्देन सह न भवति इति सारांशः वर्तते अस्य सूत्रस्य। इदं सूत्रं पूर्णम्। अर्थमहं पुनः वदामि, ध्यानेन शृण्वन्तु। The word yatha is compounded only when it does not convey similarity. Thus there is no compound here. अतः अत्र समासः नास्ति। कुत्र नास्ति समासः? यथा हरिस् तथा हरः, अत्र समासः नास्ति। The term yatha conveys resemblance with Hari. Hence, the compound either by sadrishya or by yathartha is prohibited. Prohibited नाम निषिध्यते। समाप्तम्। इदं सूत्रं समाप्तम्। अग्रे गच्छामः वा? आम् जी आम्। भवतु।
यावदवधारणे, यावत् अवधारणे इति पदविभागः द्विपदात्मकं सूत्रं। द्विपदात्मकं सूत्रं नाम पदद्वयं वर्तते अस्मिन् सूत्रे। महोदय, एकं are you sharing anything? किं प्रक्रिया विषये अहं प्रेषयिष्यामि पुनः। अत्र विचाराः एव सन्ति, प्रक्रिया नास्ति खलु अत्र। प्रक्रिया विषये अग्रे आगमिष्यति, तदहं प्रेषयिष्यामि। भोः, भवतां सकाशे टेक्स्ट बुक् अस्ति खलु? टेक्स्ट बुक् अस्माभिः प्रथमपाठे भवतां कृते एकं लिङ्क् प्रेषितं सिद्धान्तकौमुद्याः। नास्ति जी। भोः, प्रेषितम्, एवं पश्यतु भवती। पुनरपि एकवारं प्रेषयिष्यामि। भवतु, पुनः अद्य प्रेषयामि। धन्यवादः। तर्हि तत्र किम् अस्ति इत्युक्ते भवतां सम्पूर्णः ग्रन्थः वर्तते, तत्र टेक्स्ट बुक्। भवन्तः एवं पुस्तकं यथा उद्घाटयन्ति एकैकं पुटं पेपर्, तद्वत् एवमेवं कुर्वन्ति चेत् अग्रे गच्छति तत्। तत्र समासप्रकरणमपि भवति। अतः वस्तुतः यदा अहम् अध्यापयेयं तदानीं भवद्भिः तद् द्रष्टव्यम्। यदि विशिष्टा कापि प्रक्रिया भवति चेत् अहं दर्शयिष्यामि। भवतु, इदं सूत्रं समाप्तम्, अग्रे गच्छामः। यावदवधारणे, विषयः अवगतो वा न वा? अमुं विषयं भवन्तः वदन्तु, अनन्तरम् अहम् अग्रे गच्छामि, नो चेत् एवं न। विषयस्य ज्ञानं जातं वा न वा? महोदय, अस्तु, अग्रे गच्छामः। यावदवधारणे, यावत् अवधारणे इति पदविभागः। यावत् इति शब्दः, यावत् इति अव्ययम् समर्थेन सुबन्तेन सह समस्यते। पश्यन्तु, यावत् इति अव्ययं वर्तते, यत् अव्ययं नाम इंडिक्लिनेबल। अव्ययस्य लक्षणम् अस्माभिः पूर्वम् उक्तं खलु, भवद्भिः लिखितं सर्वैः। सदृशं त्रिषु लिङ्गेषु सर्वासु च विभक्तिषु। तर्हि यावत् इति यद् अव्ययं वर्तते, इदम् अव्ययं कस्मिन् अर्थे वर्तमानम्? अवधारणे अर्थे। किं नाम अवधारणम्? पश्यन्तु, तद् ज्ञास्यामः। यावदवधारणे, यावत् अवधारणे, यावत् इत्येतदव्ययम् अवधारणार्थे वर्तमानम्। conveying the meaning of limitation or ascertainment. ascertainment इत्यस्मिन् अर्थे अथवा लिमिटेशन इत्यस्मिन् अर्थे यावत् इति यदव्ययं वर्तते, तद् समर्थेन सुबन्तेन सह समस्यते। सीमा अस्ति अत्र। सीमा अस्ति। ascertainment, limitation, तस्मिन् अर्थे यद् अव्ययं वर्तते यावत् इति, तद् समर्थेन सुबन्तेन सह समस्यते। सुबन्तेन सह नाम सुबन्तं पदम्। सुबन्तेन सह समस्यते इति चेत् उपकृष्णं, कृष्णस्य समीपं, कृष्णाङ्गस् इति पदम् अस्ति खलु, समासः भवति। तर्हि सुबन्तं नाम तदेव। सुप् नाम प्रत्ययः, सुप् अन्ते यस्य तद् सुबन्तं। किं तत् सुबन्तं? सुबन्तम् इति चेत् पदम्। पदं नाम वर्ड। नौन्, प्रणौन् इत्यादिकं सर्वम् आगच्छति तत्। तर्हि यावत् इत्येतदव्ययं कस्मिन् अर्थे वर्तमानम् अव्ययम्? लिमिटेशन इत्यस्मिन् अर्थे अथवा
असर्टेन्मेंट इत्यस्मिन् अर्थे वर्तमानम् अव्ययम् समर्थेन सुबन्तेन सह समस्यते इति सूत्रार्थः। सूत्रार्थः सरलः वर्तते, स्पष्टः वर्तते। अवधारणं किं तन्मात्रं ज्ञातव्यम् अस्माभिः। असर्टेन्मेंट अथवा लिमिटेशन उदाहरणं पश्यन्तु। किम् उदाहरणं वर्तते अस्य? यावन्तः श्लोकाः तावन्तः अच्युत प्रणामाः। यावत् श्लोकं पश्यन्तु, यावन्तः श्लोकाः तावन्तः अच्युत प्रणामाः। यावत् श्लोकम् इति उदाहरणं दत्तम्। अहम् इतोपि किञ्चित् पूरयामि अत्र। यावत् श्लोकं प्रणमति, देवदत्तः कियद्वारं प्रणमति? हाउ मेनी टाइम्स द देवदत्ता बोws डाउन इति चेत् यावत् श्लोकं प्रणमति। इदानीं भवताम् अर्थः स्पष्टः भविष्यति। कश्चित् वर्तते, तस्य नाम देवदत्तः अस्ति। सः किं करोति इति चेत् सः पूजां कुर्वन् मध्ये मध्ये प्रणामम् अपि करोति। तर्हि अन्यः कश्चित् द्रष्टा यः वर्तते, तस्य मनसि जिज्ञासा जाता। He wanted to know that how many times the Devdatta bows down. तदानीम् उच्यते यावत् श्लोकम्, यावन्तः श्लोकाः तावन्तः अच्युत प्रणामाः। यावन्तः श्लोकाः सन्ति, श्लोकाः 11 सन्ति इति चिन्तयामः। श्लोकाः स्टैन्जास्, श्लोकाः कति सन्ति इति चिन्तयामः? 11 सन्ति इति चिन्तयामः। तर्हि एकं श्लोकं पठति, पुनः प्रणामं करोति, पुनः एकं श्लोकं पठति, पुनः प्रणामं करोति। तर्हि श्लोकस्य संख्या यावती वर्तते तावती संख्या प्रणामस्य वर्तते। किं भोः अवगतम्? यावत् श्लोकं प्रणमति, पश्यन्तु। तर्हि यावन्तः श्लोकाः तावन्तः अच्युत प्रणामाः। अच्युतः इत्युक्ते कृष्णः। यावन्तः श्लोकाः तावन्तः अच्युत प्रणामाः। तर्हि इदानीं यावत् श्लोकम् इति समस्तं पदम् अस्ति इदम्। इदानीं यथा उपकृष्णम् इति अव्ययीभाव समासस्य उदाहरणं, तद्वदेव यावत् श्लोकम् इत्यपि उदाहरणं वर्तते। कस्य उदाहरणं वर्तते? अव्ययीभाव समासस्य। यतोहि अत्रापि अव्ययीभाव समासः जातः। किमर्थं? पूर्वपदार्थस्य प्राधान्यमस्ति अत्र। अवधारणार्थस्य प्राधान्यं वर्तते। अवधारणं नाम असर्टेन्मेंट अथवा लिमिटेशन। अवगतम्? तर्हि यावत् श्लोकं प्रणमति, the word yavat in the sense of ascertainment limitation is compounded महोदय, अत्र यावत् अव्ययमस्ति खलु? अव्ययः अस्ति खलु? सत्यं सत्यं। तर्हि यावन्तः श्लोकः कथं भवति तत्र? यावन्तः इदानीं समीचीनः प्रश्नः, समीचीनः प्रश्नः। अयम् अव्ययीभाव समासः नित्यः वा अनित्यः वा? नित्यः खलु? तर्हि नित्य समासस्य किं लक्षणम्? अस्वपद विग्रहः खलु? तर्हि यावत् श्लोकम् इत्यत्र यः यावत् इति शब्दः, सः यावत् इति शब्दः यावन्तः श्लोकाः इत्यत्र नास्ति। सः शब्दः अन्यः। ओ अवगतं? समीचीनः प्रश्नः। यावत् अव्ययमपि अस्ति, यावत् अन्य प्रातिपदिकम् अपि अस्ति। सत्यं सत्यं। यः अव्ययं नास्ति। अव्ययं नास्ति। परन्तु उभयोः अर्थः समानः अस्ति।
अर्थ अर्थ साम्यं स्यात् स्यादेव अतः खलु तथा दर्शितः अस्ति, तथा उदाहरणं दर्शितम्। अस्तु, धन्यवादः। भवतु। यावन्तः श्लोकाः तावन्तः अच्युत प्रणामाः। अग्रे गच्छामः। स्पष्टं वा भोः? अग्रे गच्छामः। सुप्रतिना मात्रार्थे, सुप् प्रतिना मात्रार्थे इति त्रिपदात्मकं सूत्रम्। सुप् इति प्रथमा विभक्ति एकवचनं, प्रतिना इति तृतीया विभक्ति एकवचनं, मात्रार्थे इति सप्तमी एकवचनं। सूत्रार्थः एवं वर्तते। A sup affix is compounded with the indeclinable prati, meaning a little. पश्यन्तु, अर्थः स्पष्टः। मात्रा, मात्रा इत्यस्य को अर्थः? ए लिटिल। लिटिल बिट इति वयं वदामः खलु। अल्पः अल्पः अल्पम् अल्पं किञ्चित्। किञ्चित् यथा यथा भोजन समये कोऽपि सूपं परिवेशयति, someone is serving the dal, तर्हि वयं किं वदामः? कोञ्चं। तर्हि तस्मिन् अर्थे अत्र मात्रा इति शब्दः वर्तते। ए लिटिल, यथा ए लिटिल ऑफ वेजिटेबल्स। अवगतम्? एवं पश्यन्तु उदाहरणं। तर्हि यद्यपि कौमुद्याम् अर्थः न दत्तः, किन्तु अर्थः स्पष्टः वर्तते सूत्रस्य। कः सः अर्थः उच्यते मया? सुबन्तं प्रतिना सह समस्यते। सुबन्तं, सुबन्तं नाम सुप् प्रत्ययान्तं। रामः रामौ रामाः इति सुबन्तं। गच्छति गच्छतः गच्छन्ति इति सुबन्तं नास्ति, तिङन्तं वर्तते तद् वर्ब। अत्र सुबन्त विषये चर्चा भवति। तर्हि सुप्, सुप् इत्युक्ते प्रत्ययाः, प्रत्ययग्रहणे तदन्तग्रहणं सुबन्तं। सुबन्तं प्रति इति शब्देन सह समस्यते। प्रतिना, प्रति इति अव्ययं वर्तते एकम्। तर्हि सुबन्तं प्रतिना सह समस्यते। सुप् प्रत्ययान्तः शब्दः प्रति इति अव्ययेन सह समस्यते। कस्मिन् अर्थे समासः भवति? मात्रार्थे। ए लिटिल इत्यर्थः भवति चेत् तदानीं तत्र समासः भवति। उदाहरणं पश्यन्तु। शाकस्य लेशः शाकप्रति कौमुद्यां सूत्रार्थः न दत्तः। कौमुद्यां सूत्रार्थः न दत्तः, किन्तु मया उक्तः भवतां कृते कौमुद्यां केवलम् उदाहरणं दत्तं। किमर्थम् इति चेत् सूत्रार्थः स्पष्टः वर्तते। भवतु, तथापि सूत्रार्थः उक्तः मया भवतां सौकर्याय। अग्रे गच्छामः। शाकस्य लेशः शाकप्रति, अस्य सूत्रस्य उदाहरणं वर्तते। शाकस्य लेशः शाकप्रति, a little of vegetables। शाकस्य लेशः शाकप्रति। पश्यन्तु, इदानीं किञ्चित् परिवर्तनम् अस्ति। किं तत् परिवर्तनम् इति भवन्तः एव वदिष्यन्ति। अत्र I will make you to tell। पश्यन्तु कथम्। अग्रे आगच्छामि, अग्रे आगच्छामि। अयं यशोवर्धनः वक्तुमुद्यतः, किन्तु न वदामि। न वदतु न वदतु, अहम् अग्रे आगच्छामि, सर्वेभ्यः वाचयिष्यामि। नौ I will not do any magic।
बट आई विल मेक यू टू डू मैजिक। इदानीं पश्यन्तु, भवन्तः चमत्कारं करिष्यन्ति। इदानीं भवतु पश्यन्तु, उदाहरणं स्पष्टम् उदाहरणं वर्तते शाकप्रति। शाकस्य लेशः, शाकप्रति इत्यस्य कोऽर्थः वर्तते? शाकस्य लेशः। शाकप्रति इति उदाहरणं। सुप्रतिना मात्रार्थे इति सूत्रस्य उदाहरणं किं वर्तते? शाकप्रति। शाकप्रति इति समासस्य विग्रहवाक्यं किम् इति चेत् शाकस्य लेशः। भोः, शाकस्य प्रति इति किमर्थं नोच्यते इति चेत् नित्यसमासः खलु। उपकृष्णम् इत्यस्य विग्रहवाक्यं कृष्णस्य उपा इति नोच्यते अस्माभिः। किमर्थम् इति चेत् नित्यसमासः। तद्वदेव शाकप्रति सुप्रतिना मात्रार्थे इति सूत्रस्य उदाहरणं वर्तते शाकप्रति। शाकप्रति इत्यस्य विग्रहवाक्यं वर्तते शाकस्य लेशः। भोः, शाकस्य लेशः इति किमर्थं वदति? शाकस्य प्रति इति किमर्थं न वदति इति चेत् नित्यसमासः अस्ति अयम्। नित्यसमासस्य स्वपदविग्रहः न भवति। नित्यसमासस्य स्वपदविग्रहः न भवति। स्पष्टं भवतु। इदानीं पश्यन्तु, अत्र किं जातमस्ति। उपकृष्णम् इत्यत्र अव्ययं किम् अस्ति, सुबन्तं किम् अस्ति वदन्तु। उप अव्ययं कृष्ण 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 कृष्णस्य इति सुबन्तम्। अग्रे अग्रे आगच्छामः। अधिहरि इत्यत्र अव्ययं किं, सुबन्तं किम्? अधि इति अव्ययं, हरि इति सुबन्तं। तर्हि शाकप्रति इत्यत्र प्रति अव्ययं। तर्हि अव्ययं पूर्वं किमर्थं नास्ति? प्रतिना। इदानीं सुबन्तेन सह अव्ययं समस्यते इति न, सुबन्तम् अव्ययेन सह समस्यते। Now the dimension has changed. अवगतम्? इतः पूर्वं किम् आसीत्? समीपार्थे विद्यमानम् अव्ययं समर्थेन सुबन्तेन सह समस्यते। विभक्त्यर्थे वर्तमानम् अव्ययं समर्थेन सुबन्तेन सह समस्यते इति आसीत् खलु पूर्वम्। इदानीं किं जातं? सुबन्तम् अव्ययेन सह समस्यते। अवगतम्? तर्हि इदानीं सुप्रतिना मात्रार्थे इति सूत्रं यद्वर्तते, अस्मिन् सूत्रे प्रथमान्तं किम्? सुप् प्रतिना मात्रार्थे इत्यत्र प्रथमान्तं किम् अस्ति भोः? सुप्। तर्हि उपसर्जन संज्ञा सुबन्तस्य भविष्यति वा प्रति इत्यस्य भविष्यति वा? तर्हि पूर्वनिपातः कस्य भविष्यति? उपसर्जनं पूर्वं, सुबन्तमेव उपसर्जन संज्ञकम् अस्ति, तस्यैव पूर्वनिपातः। अतएव शाकप्रति इत्यत्र शाकस्य इति यद् सुबन्तं तस्यैव पूर्वप्रयोगः भवति, न तु प्रति इत्यस्य। किमर्थं? प्रति इति यद् अव्ययं वर्तते तद् प्रथमान्ततया न पठितं सूत्रे। प्रथमान्ततया नाम प्रथमा विभक्त्यन्ततया न पठितं सूत्रे। प्रतिना, हरिणा तृतीयान्ततया पठितम्। अतः तस्य उपसर्जन संज्ञा नास्ति। नास्ति चेत् पूर्वनिपातः अपि न भविष्यति। कस्य प्रथमान्तत्वम् अस्ति? सुबन्तस्य। तस्यैव उपसर्जन संज्ञा, तस्यैव समासे पूर्वप्रयोगः भविष्यति। चमत्कारः जातो वा न वा? भवतु। अयं विषयः स्पष्टः इदानीं भवताम्? अग्रे गच्छामः। मात्रार्थे किम्? वै से ए लिटिल। ए लिटिल इत्यस्मिन् अर्थे एव
प्रति इति अव्ययं समस्यते इति किमर्थम् उक्तं सूत्रे? तस्य समाधानम् उच्यते। एवं किमर्थम् उक्तम्? Why Panini has said like this? उदाहरणं प्रत्युदाहरणं दत्तमस्ति। वृक्षं प्रति विद्योतते विद्युत्। पश्यन्तु, वृक्षं प्रति विद्योतते विद्युत्। Lightning flashes in the direction of tree. तर्हि वृक्षं प्रति विद्योतते विद्युत्। अत्रापि प्रति इति शब्दः अस्ति, किन्तु अत्र प्रति इति शब्दः मात्रार्थे नास्ति। ए लिटिल इत्यस्मिन् अर्थे नास्ति, अन्यस्मिन् अर्थे अस्ति। अतः अत्र तु सः समासः मा भूत्। In this sense, there should not be compounded word. That's why Panini has added this word in this formula. Kim matrarthe? Matrarthe yadi asti prati iti shabdah tadanimeva samasa. परन्तु मात्रार्थे तत्र विद्युत् इति तत्र उपयोगं न कुर्मः खलु? न तत्र वृक्षं प्रति विद्योतते विद्युत् इत्यत्र प्रति इति शब्दः मात्रार्थे नास्ति, लक्षणार्थे वर्तते। विलक्षणं नाम चिह्नं। वृक्षं प्रति टुवर्ड्स किं भोः? किं? वृक्षं प्रति मीन्स टुवर्ड्स द ट्री, राइट? टुवर्ड्स द ट्री, टुवर्ड्स द। अवगतं भोः? सर्वं स्पष्टमस्ति, अग्रे गच्छामः। महोदय, एकः प्रश्नः अस्ति। तत्र प्रत्येकमपि अस्ति खलु अव्ययीभावसमासः? तत्र मात्रार्थः तु नास्ति, एकम् एकं प्रति प्रत्येक इति अस्ति खलु? वीप्सार्थे अव्ययीभावः उक्तः खलु? तर्हि तत्र वीप्सार्थे प्रति अस्ति, परन्तु अत्र लिखितं केवलं मात्रार्थे एव प्रति शब्द समस्यते। न इदानीं तत्र पूर्वपदं किम् अस्ति? तत्र पूर्वपदं प्रति अस्ति। अत्र अस्तु। नाम यत्र प्रति उत्तरपदम् अस्ति तत्र केवलं मात्रार्थे एव भवति। मात्रार्थे भवति तत्र। पश्यतु, चमत्कारः भवति वा न वाध्ययनस्य? यत्र पूर्वपदम् अस्ति तत्र तु वीप्सार्थे भवति एव। तत्र वीप्सार्थः भवति। यत्र तु उत्तरपदं भवति तत्र मात्रार्थः भवति। भवतु, समीचीनम्। अग्रे गच्छामः। भोः, इदम् अवगतं वा न वा? वृक्षं प्रति विद्योतते विद्युत्। लाइटनिंग फ्लैशेस इन द डायरेक्शन ऑफ ट्री। तर्हि अत्र प्रति इति शब्दः डायरेक्शन इत्यस्मिन् इत्येतम् अर्थं बोधयति, द्योतयति। अतः अत्र मात्रार्थः नास्ति, अतः अत्र समासः न भवति। वृक्ष शब्दस्य वृक्षं प्रति, वृक्षं द्वितीयान्तं वर्तते, सुबन्तं। तद् वृक्षम् इति द्वितीयान्तं सुबन्तं प्रति इत्यनेन सह अत्र न समस्यते। किमर्थम् इति चेत् तत्र प्रति इति शब्दः मात्रार्थे नास्ति। यदि मात्रार्थे इति पदं न स्यात् सूत्रे, तर्हि वृक्षं प्रति विद्योतते विद्युत्, अत्रापि वृक्षम् इति सुबन्तं प्रतिना सह समस्येत। किन्तु अत्र समासः इष्टः न भवतु। अग्रे गच्छामः। शाकस्य लेशः शाकप्रति। भोः, इदानीम् अयं शब्दः कुत्र प्रयोक्तुं शक्यते? भवन्तः पृच्छेयुः। भोः, शाकप्रति इति शब्दः अस्ति। तर्हि भवन्तः कस्यापि गृहे अतिथयः सन्ति, यू आर द गेस्ट्स, तत्र भोजनं भवति। तर्हि आतिथेयः यः वर्तते, आतिथेयः यः वर्तते, आतिथेयः नाम गृहस्वामी यः वर्तते,
येन निमंत्रणं दत्तं सः किं वदति इंकेम తీసుకుంటారండి చెప్పండి क्या लेंगे आप और बताइए इति पृच्छति खलु तदानीं किं वक्तव्यं भवद्भिः शाकप्रति सूपप्रति किं भोः अवगच्छन्ति अस्य शब्दस्य प्रयोगः तादृशे स्थले करणीयः एकवारं तत् शब्दं वाक्येन उपयोगं करोतु भवान् किम् इतोपि इच्छति भोजने इति चेत् शाकप्रति तावदेव ए लिटिल करी ओनली वन वर्ड शाकप्रति इति वक्तव्यं थोड़ी सब्जी दे दीजिए किंचित् पर्याप्तं किंचित् इत्युक्ते किं किंचित् शाकं तर्हि स एवं रूपेण वक्तव्यम् आचार्य चाय प्रति इति अपि भवितुम् अर्हति वा अभो अवश्यं दुग्ध प्रति इति अपि सत्यं सत्यं भवति असमस्या जलस्य लेशः जलप्रति भवतु अग्रे अक्षशलाका संख्याः परिणा अक्षशलाका संख्याः परिणा इति पदविभागः द्विपदात्मकं सूत्रम् अक्षशलाका संख्याः इति प्रथमा बहुवचनं परिणा इति तृतीया विभक्ति एकवचनं यथा हरि शब्दस्य तृतीयान्तं रूपं हरिणा इति भवति तद्वत् परि इति शब्दस्य तृतीयैकवचने रूपं परिणा तर्हि इदानीं सूत्रार्थः न दत्तः अस्ति किन्तु उच्यते पश्यन्तु अक्ष इत्येतत् सुबन्तं शलाका इत्येतत् सुबन्तं संख्यावाचि सुबन्तञ्च परिणा सह समस्यते सः अव्ययी भावः अर्थः स्पष्टः अक्ष इत्येतत् अक्ष इत्येतत् सुबन्तम् अक्ष इति शब्दः कीदृशः शब्दः भवेत् सुप् प्रत्ययान्तः भवेत् अक्ष इत्येतत् सुबन्तं शलाका इत्येतत् सुबन्तं संख्यावाचि सुबन्तम् 1 2 3 इत्यादि संख्याः सन्ति खलु तर्हि अक्ष इत्येतत् सुबन्तं शलाका इत्येतत् सुबन्तं संख्यावाचि सुबन्तञ्च परिणा सह समस्यते इदानीं पश्यन्तु the word aksha किं भोः परिणासः समस्यन्ते एतानि सुबन्तानि अक्षा शलाका संख्या इत्येतानि सुबन्तानि संख्या नाम संख्यावाचि शब्दाः कीदृशाः शब्दाः इति चेत् सुबन्ताः परि अव्ययम् अस्ति वा परि इति अव्ययं वर्तते परिणासः समस्यन्ते अतः बहुवचनं दत्तमत्र समस्यन्ते इति वक्तव्यम् अक्षशलाका संख्याः परिणासः समस्यन्ते इति सूत्रार्थः सूत्रार्थः अन्य एवम् अस्ति the word aksha the word shalaka and the numeral are compounded with the indeclinable pari अवगतम् भवतु तर्हि सूत्रार्थः एवम् अस्ति इदानीम् अत्र किमपि विवरणं दीयते
किं विवरणम् इति चेत् पश्यन्तु, द्यूतव्यवहारे पराजये एवायं समासः। द्यूतव्यवहारे पराजये एव अयं समासः। अक्षेण विपरीतं वृत्तम् अक्षपरि। किं वदति अयं ग्रन्थकारः इति चेत्, अनेन सूत्रेण यः समासः भवति सः समासः पराजय विषये एव भवति। डिफीट पराजयः अथवा लॉस इत्यस्मिन् विषये एव अयं समासः भवति। नाम अक्षशब्दः परिणासः पराजय विषये एव समस्यते। शलाका शब्दः परिणासः पराजय विषये समस्यते। विषयः नाम सब्जेक्ट, संदर्भः। संख्या परिणासः पराजये समस्यते। कथं पश्यामः कथम् इति। तदेव उच्यते द्यूतव्यवहारे। द्यूतव्यवहारे नाम द्यूतक्रीडायां। द्यूतक्रीडा भवति खलु आधुनिक भाषायां वक्तव्यं चेत् गैम्बलिंग। महाभारते द्यूतक्रीडा जाता। अद्यत्वे कैसीनो इति किमपि भवति खलु। कैसीनोस् किमपि भवन्ति तत्रापि क्लब् एतत् क्लब् अस्ति खलु। क्लब् मध्ये कसिनो इति भवति, काचित् क्रीडा भवति तत्र। तद् आधुनिकभाषायां द्यूतक्रीडा सा एव वर्तते। तर्हि आधुनिकभाषायां प्रयोक्तुं शक्यते अयं शब्दः तस्मिन् विषये। तर्हि तस्यां क्रीडायां पराजयः यदा भवति तदानीमेव एते शब्दाः प्रयोक्तव्याः। किमर्थम् इति चेत् पराजय विषये एव अयं समासः भवति इत्युक्तम्। अहम् अस्य सूत्रस्य रहस्यम् अपि वदिष्यामि अग्रे। आदौ सम्पूर्णं विषयं जानीमः। अत्र विषयः तदेव वदति, द्यूतव्यवहारे पराजये एव अयं समासः। अक्षेण विपरीतं वृत्तम् अक्षपरि। पश्यन्तु, अक्षपरि इत्यस्य कः अर्थः वर्तते पश्यन्तु। The compound is confined to the sense of loss in gambling only. सूत्रार्थः पश्यन्। नाम वाक्यं यदुक्तं कौमुद्यां, द्यूतव्यवहारे पराजये एव अयं समासः। The compound is confined to the sense of loss in gambling only. इदानीम् अक्षपरि इत्यस्य अर्थं पश्यन्तु। अक्षपरि इत्यस्य अर्थः वर्तते अक्षेण विपरीतं वृत्तम् अक्षपरि। The reverse caused by a dice। अक्षपरि इत्यस्य अर्थः। शलाकापरि, शलाकापरि, an unlucky throw of ivory pieces leading to a loss। एकपरि, reverse throw by one causing defeat। शलाका इत्युक्ते किं महोदय? शलाका तत्र नाम क्रीडायाम् उपयुज्यमानं किमपि साधनं। क्रीडायां, द्यूतक्रीडायाम् एवं किमपि हस्ते स्वीकृत्य पाचिकलु इति वदन्ति तेलुगु भाषायां। डैस्। संस्कृते दण्डमस्ति। दण्डः। पुनः डैस् एव अस्ति वा? डैस्। अक्ष इत्युक्ते डैस्। अक्ष शलाका इत्युक्ते इत्युक्ते दण्डम्। भो, शलाका इत्युक्ते दण्डः इति न। शलाका इत्युक्ते द्यूतक्रीडा। एकः शब्दः एकैकस्मिन् सन्दर्भे एकैकम् अर्थं वदति। शलाका इत्युक्ते द्यूतक्रीडायाः किमपि साधनं स्यात्। अद्यत्वे द्यूतक्रीडा न भवति खलु, वयं न जानीमः कथं स्यात् इति।
किन्तु कापि शलाका भवति तत्र। अहम् एवम् अनुमिनोमि, शलाका इत्युक्ते पाचि खलु, तेलुगु भाषायां वदन्ति, हिंदी भाषायां पासा इति वदन्ति। ओ पासा पासा पलट गया। रोप एव, रोप न न रोप इत्युक्ते पाशः, तालव्य शकारः। अस्तु अस्तु। हिंदी भाषायां दन्त्य सकारः वर्तते, पास। अवगतम्? हिंदी तेलुगु भाषायां पाचिकलु इति वदन्ति, हिंदी भाषायां पासा इति वदन्ति, संस्कृत भाषायां शलाका इत्युच्यते। शलाका इत्युक्ते डैस्। अवगतं? भवतु। इदानीं पश्यन्तु, उदाहरणेन ज्ञायते किं किम् अस्ति इति। एकैकस्य उदाहरणस्य अर्थं वदामि, पश्यन्तु। अक्षपरि, अक्षेण विपरीतं वृत्तम् अक्षपरि। महोदय, परिशब्दस्य अर्थं किम् अस्ति? न न न न न न अत्र परि इति शब्दः विपरीतं पराजयं सूचयति अत्र, तावदेव। अवगतं? नाम पाणिनिना परि इत्यनेन सह समासः कृतः अक्षशब्दस्य। कस्मिन् विषये समासः कृतः? द्यूतक्रीडायां पराजय विषये एव समासः कृतः। अनेन किं ज्ञायते? अत्र परि इति शब्दः पराजयं द्योतयति। किं प्रकारकं पराजयं द्योतयति इति चेत्, परि इति शब्दः अक्षशब्देन सह यदा समस्यते तदानीं परि इति शब्दः विपरीतं वृत्तम् इत्येतादृशम् अर्थं सूचयति। उदाहरणं वदामि अहम्, उदाहरणं वदामि। डैस् वर्तते, डैस् नाम शलाका, शलाका न अक्षम, अक्षद्वयं भवति। पासे दो होते हैं ना, पाचिकल रेंडुंटाई। तर्हि युधिष्ठिरेण षट् इति संख्या उक्ता इति चिन्तयामः। भोः ध्यानेन शृण्वन्तु, चित्रं बुद्धौ आनयन्तु। युधिष्ठिरेण शकुनेः कृते षट् इति संख्या उक्ता, 6। तर्हि एकस्यां शलाकायां संख्यात्रयं तु आगतम्, किन्तु अन्या या शलाका वर्तते, अनदर डाइस, तत्र 3 इति संख्या उपरि नागता, 3 इति संख्या नीचे ही गता वर्तते। किं भोः अवगच्छन्ति? आम् आम्, एतत् साधु एव क्रीडायां। क्रीडायां डाइस द्वयं भवति। पासा पलट गया। पासा पलट गया, 2 पासे हैं। युधिष्ठिर ने कहा भाई मुझे 6 चाहिए, तो उन्होंने पासा डाला शकुनी ने, तो 3 छेद तो ऊपर आ गए, किंतु दूसरा जो पासा था वो उल्टा पड़ गया। तो किं जातम? युधिष्ठिरस्य पराजयः केन द्योत्यते? एकस्य अक्षस्य विपरीतपातेन पराजयः द्योत्यते युधिष्ठिरस्य। अवगतम्? आम्, अत्र किम् अस्ति चेत् एकेन विपरीतं वृत्तम् इति अर्थः। भोः, वृत्तं नाम जातं, हैपेंड, विपरीतं वृत्तम्, एकेन विपरीतं वृत्तं। One has turned wrong. One has turned wrong. अवगतम्? यदि अन्यः अपि अक्षः सरलरीत्या पतेत् तर्हि युधिष्ठिरस्य विजयः भवेत्। भवतु, अग्रे गच्छामः। महोदय, वाक्ये कृपया प्रयोजयतु अक्षपरि, शलाकापरि, एकपरि। द्यूतक्रीडायाम् अक्षपरि सञ्जातम् इति वदामः। तत्र एकपरि अपि द्यूत विषये एव अस्ति खलु? एकपरि नाम इदानीम् अस्माभिः महाभारते दृष्टं तथा नाटके।
किन्तु द्यूतक्रीडायाः बहवः प्रकाराः स्युः। तान् प्रकारान् वयं न जानीमः खलु। तत्र संख्या अपि प्रयोक्तुं शक्यते। किम् अस्ति इति तत्सर्वम् इदानीम् अस्माभिः कथं ज्ञातुं शक्यते द्यूत, किन्तु आधुनिक विषयेषु अस्य प्रयोगः कर्तुं शक्यते। यदि कजिनो कथं क्रीडन्ति इति कश्चित् जानाति तर्हि तत्र वक्तुं शक्यते, कश्चित् प्रयोगः कर्तुं शक्यते। परन्तु यः प्रयोगः अस्ति तत् केवलं द्यूतविषये एव करणीयः। द्यूतविषये। किन्तु इदानीं भवन्तः वदेयुः द्यूतक्रीडा इदानीं न भवति खलु इति चेत् तथा नास्ति। द्यूतक्रीडा इदानीमपि भवति। द्यूतक्रीडा इत्युक्ते परिश्रमं विना केवलं हस्तलाघवेन धनार्जनम् इति द्यूतक्रीडा इति चिन्तयन्तु। सट्टेबाजी किमपि परिश्रमं विना, क्रिकेट बेट्टिंग, बेट्टिंग तत्सर्वं द्यूतक्रीडायाम् अन्तर्भवति। तत्सर्वं भवतु महोदय। द्यूत भिन्न संदर्भे पराजय सूचकम् अव्ययम् अथवा किं भवति? नाम इदानीं द्यूतक्रीडा भवेत् सा न भिन्न संदर्भे अस्ति चेत् परि किं सूचयति? परि इति शब्दः वा? परि इति शब्दस्य बहवः अर्थाः सन्ति भोः। पराजय तु न परि इति शब्दः सर्वतोभावे वर्तते। परीक्षा, परीक्षा इत्यत्र परि इति शब्दः वर्तते। परि इत्युक्ते सर्वतोभावेन అన్ని విధాలుగా ఈక్షణ చేయడమే పరీక్ష। అర్థమైందా? పరి इति शब्दस्य बहवः अर्थाः सन्ति। बहवः परीक्षा इत्यत्र परि इति शब्दः वर्तते। परिचयः इत्यत्र परि इति शब्दः वर्तते। परिवारः इत्यत्र परि इति शब्दः वर्तते। किं भोः, बहवः अर्थाः सन्ति परि इति शब्दस्य। अग्रे गच्छामः। तर्हि अक्षेण विपरीतं वृत्तम् अक्षपरि, शलाकया विपरीतं वृत्तं शलाकापरि, एकेन विपरीतं वृत्तं एकपरि, द्वाभ्यां विपरीतं वृत्तं द्विपरि, त्रिभिः विपरीतं वृत्तं त्रिपरि, चतुर्भिः विपरीतं वृत्तं चतुष्परि, पंचभिः विपरीतं वृत्तं पंचपरि। एवं प्रयोगाः अवगतम्? तर्हि अक्ष इति शब्दः, शलाका इति शब्दः एवं संख्यावाचकः शब्दः। द्वि, त्रि, चतुर्, पंच एते सर्वेपि संख्याशब्दाः सन्ति। अग्रे इदानीम् इतः अग्रे किञ्चित् परिवर्तनं भवति अव्ययीभावसमासे। ध्यानेन श्रोतव्यम्। विभाषा, विभाषा इति सूत्रं वर्तते। इदं किं सूत्रं वर्तते? विभाषा अधिकारोऽयम्, अधिकारसूत्रं वर्तते। इदं षड्विधानि सूत्राणि सन्ति खलु। संज्ञा च परिभाषा च विधिर्नियम एव च अतिदेशोऽधिकारश्च षड्विधं सूत्रलक्षणं। विभाषा इति अधिकारसूत्रं वर्तते। एतत् सामर्थ्यादेव प्राचीनानां नित्यसमासत्वं। पश्यन्तु, विभाषा इति अधिकारसूत्रं वर्तते। कुत्र पठितम् इदं सूत्रं सूत्रकारेण इति चेत् अव्ययीभावः इति सूत्रं पठितम्, अव्ययं विभक्ति इत्यादि सूत्रं पठितं, बृहत् सूत्रं प्रधानं सूत्रं पठितम्। which formula covers 90% of the avyayibhava samasa compounds. 90% of the avyayibhava samasa, avyayibhava compounded words. 90% ये शब्दाः सन्ति अव्ययीभाव समासस्य
तेषां सर्वेषां प्रायः संग्रहः अव्ययं विभक्ति इति सूत्रेण कृतः। तत्सर्वं सूत्रं पठितं सूत्रकारेण। अव्ययं विभक्ति इत्यादि सूत्रं पठितं, यावदवधारणे इति सूत्रं पठितं, सुप्रतिना मात्रार्थे इति सूत्रं पठितं, अक्षशलाका संख्याः परिणा इति सूत्रं पठितम् अव्ययीभाव समास विधायकम्। अनन्तरम् इदानीं किं सूत्रं पठति सूत्रकारः? विभाषा इति सूत्रं पठति। विभाषा इति सूत्रम् इदानीं पठति। अनेन किं ज्ञाप्यते? अनेन किं ज्ञाप्यते? अस्मात् सूत्रात् प्राक् नित्यसमासः भवति। प्राचीनानां नित्यसमासत्वम् एतत् सामर्थ्यादेव। On the strength of this sutra, सामर्थ्यं नाम strength, एतत् सूत्र सामर्थ्यात् वयं वक्तुं शक्नुमः। We can say, we can claim, किम्? अस्मात् सूत्रात् पूर्वं यः समासः कृतः अव्ययीभाव समासः सः नित्यसमासः। अस्मात् सूत्रात् अग्रे तु विकल्पेन ऑप्शनल समास प्रयोगः अपि कर्तुं शक्यते, समासरहितः प्रयोगः अपि कर्तुं शक्यते। अस्मात् सूत्रात् अग्रे येषां शब्दानाम् अव्ययीभाव समासः भविष्यति। अस्मात् सूत्रात् पूर्वं यानि सूत्राणि, तैः सूत्रैः यः अव्ययीभाव समासः कृतः सः तु नित्यः। नित्यः, नित्यः नाम ऑब्लिगेटरी, अवश्यं नमन समासः एव भवति, समासरहितः प्रयोगः न भवति तेषाम्। अवगतम्? तर्हि विभाषा इति सूत्रम् अत्र पठितं सूत्रकारेण। पूर्वं सूत्रम् आगतं खलु, अव्ययीभावः अधिकारोऽयम् इति सूत्रम् आगतं खलु। तत्रैव विभाषा इति नोक्तं सूत्रकारेण। अपि तु बहूनि सूत्राणि उक्तानि अव्ययीभाव समास विधायकानि, ततः परम् इदं सूत्रं पठति सूत्रकारः। अनेन किं ज्ञायते? अस्मात् सूत्रात् पूर्वं यः समासः विहितः सः तु नित्यः, ऑब्लिगेटरी। अतः इदानीं विकल्पेन भवति। इदानीं विकल्पेन भवति, ऑप्शनल। विभाषा इति सूत्रात् अग्रे यः समासः, अयं समासः विकल्पेन भवति। विभाषा इत्यस्य अधिकारः बहु अग्रे पर्यन्तं गच्छति, न केवलम् अव्ययीभाव समास समाप्ति पर्यन्तमेव, अपि तु बहु अग्रे पर्यन्तं गमिष्यति। अतः विभाषा इति अधिकारसूत्रं यद्वर्तते अस्य अनुवृत्तिः बहु अग्रे पर्यन्तं गच्छति इति कृत्वा व्याकरण परम्परायाम् इयं विभाषा महाविभाषा इत्युच्यते। In the व्याकरण कल्चर, व्याकरण परम्परायाम् इयं या विभाषा वर्तते, इयं विभाषा महाविभाषा इत्युच्यते। किमर्थम् इति चेत् अस्याः विभाषायाः अनुवृत्तिः बहु दूरपर्यन्तं गच्छति, महद्दूरं गच्छति। अतः इयं विभाषा महाविभाषा इत्युच्यते। अवगतं भवतु? आं जी, सम्यक् एव। विभाषा अधिकारोऽयम् एतत् सामर्थ्यादेव। on the strength of this formula, the aforesaid samasas are obligatory. एतत् सामर्थ्यादेव प्राचीनानां, प्राचीनानां नाम प्राक्तनानां, पूर्वं विद्यमानानां। कस्मात् पूर्वं विद्यमानानां? विभाषा इति अधिकार सूत्रात् पूर्वं वर्तमानानां नित्य समासत्वं। नाम विभाषा इति सूत्रात् पूर्वं यानि सूत्राणि सन्ति
तैः सूत्रैः यः समासः कृतः सः समासः नित्यः। तर्हि इदानीं प्रश्नः भवति सुप्सुपा समासः अपि नित्यो वा? भोः किं प्रश्नः कः अस्ति? किमपि नास्ति जी। प्रश्नः अयं वर्तते न अस्ति महोदय। अस्ति। इदानीं पूर्वं भूतः भूतपूर्वः कस्य समासस्य इदम् उदाहरणं? तत्पुरुषसमासः। तत्पुरुषसमासः वा केवलसमासो वा? केवलसमासः। हाँ, केवलसमासः। अयं केवलसमासः नित्यः वा अनित्यः वा? नित्यमेव। किमर्थम् इति चेत् विभाषा इति सूत्रात् पूर्वम् अस्ति खलु। भूतपूर्वः इत्यत्र येन सूत्रेण समासः कृतः तत् सूत्रम् अष्टाध्याय्यां विभाषा इति सूत्रात् पूर्वमेव वर्तते। तर्हि तेन सूत्रेण यः समासः क्रियते सोऽपि समासः नित्यः स्यात्। किन्तु तत्र स्वपद विग्रहः कथं प्रदर्श्यते? नित्यसमासश्चेत् स्वपद विग्रहः न दर्शनीयः खलु। तर्हि भूतपूर्वः इत्यस्य विग्रहवाक्यं पूर्वं भूतः इति कथम् उच्यते? प्रश्नः अवगतो वा इदानीम्? आं महोदय। आम् आचार्य। तत् समाधानम् उच्यते सुप्सुपा इति तु न नित्यसमासः। भोः सुप्सुपा इति तु नित्यसमासः नास्ति। तर्हि एतेन किम् आगतम्? विभाषा इति सूत्रात् पूर्वं यैः सूत्रैः समासः कृतः सः समासः नित्यः, किन्तु सः अव्ययीभावसमासः एव नित्यः। सुप्सुपा समासस्तु नित्यः नास्ति। सुप्सुपा समासस्तु नित्यः नास्ति। कथं नास्ति इति चेत् अत्र पुनः विचारः अस्ति। एतद्विषये अग्रिमपाठे ज्ञाताः स्मः। अद्यतनपाठे केऽपि प्रश्नाः सन्ति चेत् पृच्छन्तु। महोदय एकः प्रश्नः। अस्माभिः पूर्वं पठितं यत् अव्ययीभावसमासः पूर्वपदार्थप्रधानः। पूर्वपदार्थप्रधानः अस्ति, परन्तु शाकप्रति शलाकापरि इति उत्तरपदप्रधानः सन्ति खलु। अस्माभिः अतः प्रायः इति पदं स्थापितं खलु। प्रायः अस्तु। अतः प्रायः इति पदम् अत एव स्थापितम् अस्माभिः। पुनः उत्कृष्टाः ये ग्रन्थाः सन्ति अड्वान्स्ड् भट्टोजिदीक्षितस्य, तेषु ग्रन्थेषु इदं सर्वम् उक्तमस्ति। किं पूर्वपदार्थप्रधानः व्ययीभावः, उत्तरपदार्थप्रधानः तत्पुरुषः इति प्राचीनैः वैयाकरणैः यद् लक्षणम् उक्तं सः सर्वोऽपि प्रायोवादः इत्युक्तम्। प्रायोवादः नाम प्रायः भवति, किन्तु तस्य लक्षणस्य उल्लङ्घनमपि दृश्यते क्वचित्, किन्तु तथापि तत्र स एव समासः भवति। अस्तु, एवमस्ति। तत्रापि शलाकाप्रति मध्ये अपि अव्यय एव प्रधानम् अस्ति खलु। शलाकापरि मध्ये अपि परि एव प्रधानम् अस्ति खलु। सत्यं सत्यम्। इतोपि महोदय, अत्र यावदवधारणे इति सूत्रे यावत् इति अव्ययम् इति उक्तवान्, परन्तु अत्र यावन्तः इति किञ्चित् भेदं न अवगतं। तत् भेदः न अवगतः वा? नाम कीदृशः भेदः? अत्र यावत् इति अव्ययम् अस्ति। यावत् इति अव्ययम् अस्ति, किन्तु यावन्तः इति अव्ययं नास्ति खलु। तर्हि यावत् इति शब्दः द्विविधः वर्तते। एकः यावत् इति शब्दः तद्धितप्रत्ययान्तः। सः शब्दस्तु अव्ययं नास्ति, तस्य रूपाणि भवन्ति यावान्, यावन्तौ, यावन्तः। किन्तु एकः यावत् इति शब्दः अस्ति, सः शब्दस्तु अव्ययं वर्तते, सः तद्धितप्रत्ययान्तः न भवति।
तस्य यावत् इत्यस्य ग्रहणमस्ति अत्र। किन्तु अयं नित्यसमासः अस्ति खलु, नित्यसमासस्य स्वपदविग्रहः न भवति। तर्हि यावत् इति शब्दस्य समानार्थकः यावन्तः इति शब्दः स्वीकृतः दीक्षितेन। अवगतम्? आमां स्पष्टम्, अधुना स्पष्टम्। अत्र यावान् इति प्रातिपदिकं किं? प्रथमा एकवचनं तु यावान् अस्ति, यावान् इत्यत्रापि प्रातिपदिकं यावत् इत्येव। ओ एवम्, अस्तु। किन्तु शब्दद्वयमस्ति। यावत् इति एकः शब्दः तद्धितप्रत्ययान्तः वर्तते, सः अव्ययं नास्ति, सुबन्तं वर्तते, सः शब्दः प्रातिपदिकम् अस्ति। प्रातिपदिकं नाम तत्र पुनः सुबुत्पत्तिः भवति, रूपाणि भवन्ति तस्य। किन्तु यावत् इति एकः शब्दः, द्वयोर्भेदं केवलं प्रयोगे एव अस्माकम् अवगमनं भवति वा? सत्यं सत्यं नाम एकस्य यावत् इति शब्दस्य रूपाणि न भवन्ति, अन्यस्य रूपाणि भवन्ति। अस्तु अस्तु महोदय, स्पष्टं, धन्यवादः। अस्तु, पुनः अग्रिमकक्षायां मिलामः। धन्यवादः। धन्यवादः। शुभरात्रिः। धन्यवादः। धन्यवादः। सर्वेभ्यः नमस्कारः। सर्वेभ्यः शुभाशयाः। धन्यवादः महोदय। सर्वेभ्यः शुभाशयाः। धन्यवादः आचार्य।